ॐ श्री गुरुभ्यो नमः। हरि ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् षोडशं दशकम्। नार नारा नरनारायणावतारवर्णनम् दक्षयागं वर्णनं च। दक्षो विरिञ्चित नयोत्थमनुस्तुनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधाञ्च स्वाहां हविर्भुज सतीं गिरिशे त्वदंशे मूर्तिर्हि धर्मगृहिणीं शुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिताः कृततूर्यघोषां पुष्पोत्करान् प्रववृषुर्नुनुवुस्सु रौघाः दैत्यं सहस्रकवचं कवचैर्पूरितं साहस्रवत्सरतपःसमराभिलब्ध्वैः पर्यायनिर्मिततपःसमरौ भवन्तौ शिष्टैककण्टकमुमुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रम वात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिघाय मारम् कामो वसन्तमलयानिलबन्धुशाली विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीतस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमग्नज वसन्तसुराङ्गनावः मन्मासं मन्मासन त्विह जुषध्वमिति ब्रुवान् त्वं विस्मयेन परितस्तुवतामथैषाम् प्रादर्शयस्व परिचारक कातराक्षीः सम्मोहनाय मिलिता मदनादयस्ते त्वद्दासिका परिमलैः किल मोहमापुः दत्तान् त्वया च जगृहुसृपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं त्वाम् गर्वश दत्तां त्वया च जुगृहुस्रपयैव सर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्टोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमा वमर्षात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्धः नात्याधृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां व्यमानीत् क्रुद्धे शमर्दितमुखः स तु कृत्तशीर्षः
देवप्रसादितहरादथ लब्धजीवः त्वत्पूरितः तत्त्वत्पूरितः ऋतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश इति श्रीमन्नारायणीये नरनारायणावतारवर्णनं दक्षयागवर्णनं चेति षोडशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तदशं दशकं ध्रुवचरितवर्णनम् उत्तानपादनृपतेर्मनुर्नन्दनस्य जाया बभूव सुरुचिर्नितरामभीष्टा अन्या सुनीतिरिति भर्तुरनाधृता सा त्वामेव नित्यमगतिः शरणं गताभूत् अङ्के पितुः सुरुचिपुत्रकमुत्तमन्तं दृष्ट्वा द्रुहः किल सुनीति सुतोधिरोक्ष्यन् आचिक्षिपे किल शिशुः सुतरां सुरुच्या दुःसन्त्यजा खलु भवद्विमुखैरसूया त्वन्मोहिते पितरि पश्यति दारवश्ये दूरं दुरुक्तिनिहतः स गतो निजाम्बाम् सापि स्वकर्मगतिसन्तरणाय पुंसां त्वत्पादमेव शरणं शिशवे शशंस आकर्ण्यसोऽपि भवदर्चननिश्चितात्मा मानी निरेत्य निगरात् किल पञ्चवर्षः सन्दृष्टनारदनिवेदितमन्त्रमार्गः त्वामारराध तपसा मधुकाननान्ते ताते विषण्ण हृदये नगरीङ्गतेन श्रीनारदेन परिसान्त्वित चित्तवृत्तौ बालस्त्वदर्पितमनः क्रमवर्धितेन निन्ये कठोरतपसा किल पञ्चमासान् तावत्तपोबलनिरुच्छ्वसिते दिगन्ते देवार्थितस्त्वमुदयत् करुणान्द्रचेत्ताः त्वद्रूपचिद्रसनलीनमतेः पुरस्तात् आविर्बभूविथ विभो गरुडाधिरूढः त्वद्दर्शनप्रमदभारतरङ्गितन्तम् दृग्भ्यां निमग्नमिव रूपरसायने ते तु तुष्टुषमाणमवगम्य कपोलदेशे संस्पृष्टवानसिदरेण तथादरेण तावद्विबोधविमलं प्रणुवन्तमेनम् आभाषथात्स्तव अवगम्य तदीयभावम् राज्यञ्चिरं समनुभूय भजस्व भूयः सर्वोत्तरं ध्रुवपदं विनिवृत्तिहीनम् इत्यूचिषित्वयि गते नृपनन्दनोऽसौ आनन्दिताखिलजनो नगरीमुपेतः रेमे चिरं भवदनुग्रहपूर्णकामः ताते गते च वनमादृतराज्यभारः यक्षेण देव निहते पुनरुत्तमेऽस्मिन् यक्षैः स युद्धनिरतो विरतो मनुत्या शान्त्या प्रसन्नहृदयाद्धनदादुपेतात् त्वद्भक्तिमेव सदृढा अवृणोन् महात्मा अन्ते भवत्पुरुषनीतविमानयातः मात्रा समन्ध्रुवपदे मुदितोऽयमास्ते एवं स्वभृत्य जनपालनलोलब्धिस्त्वं वातालयाधिपनिरुन्धि ममामयौघान् इति श्रीमन्नारायणीये ध्रुवचरितवर्णनं नाम सप्तदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ अष्टादशं दशकं पृथुचरितवर्णनम्
जातस्य ध्रुवकुल एव तुङ्गकीर्तेः असंज्ञव्यजनि सुतः सवेन नामा यद्दोषव्यथितमतिः स राज्यवर्यः यद्दोषव्यथितमतिः स राजवर्यः त्वत्पादे निहितमनामवनङ्गतोऽभूत् पापोऽपि क्षितितलपालनाय वेनः पौराघैरुपनिहितः पौराघैरुपनिहितः कठोरवीर्यः सर्वेभ्यो निजबलमेव सम्पशंसन् भूचक्रे तव यजनान्ययं न्ययोत्सीत् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्रौ शलभदशामनायि वेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तदङ्ग्रे तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथिताद थोरुदण्डात् दोदर्दण्डे परिमथिते त्वमाविरासीः विख्यातः पृथुरिति तापसोपदिष्टैः सूताद्यैः परिणुतभावि भूरिवीर्यः वेनार्त्या कबलितसम्पदन्धरित्रीम् अक्रान्तन्निजधनुषा समामकार्षीः भूयस्तान्निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि यानि तानि स्वच्छन्दं सुरभितनुम् अदुदुः अदुदुः अदुदुहस्त्वम् आत्मानैयजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालुष्यतमख एत्य नीचवेषः हृत्वाश्वं तव तनयात्पराजितोऽभूत् देवेन्द्र मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे कृतोः समाप्तौ साक्षात् त्वं मधुरिपु मैक्षथा स्वयं स्वम् तद्दत्तं वरमपुलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्थं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठासनकमुखान् मुनीन् पुरस्तात् विज्ञानं सनकमुखोदितन्दधानः स्वात्मानं स्वयमगमो निवत्वनान्तसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् इति श्रीमन्नारायणीये पृथुचरितवर्णनं नाम अष्टादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ एकोनविंशं दशकं प्रचेतकथानुवर्णनम् पृथोस्तु नप्ता पृथुधर्मकर्मठः प्राचीनबर्हिर्युवतौ शतधृतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः सिसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा
तीर्थमिदं समागतः भवो भवत्सेवकदर्शनाधृतः प्रकाशमासाद्य पुरः प्रचेतसाम् उपादिशत् भक्ततमस्तवस्तवम् स्तवं जपन्तस्तममीं जलान्तरे भवन्तमासे विशतायुतं समाहं भवत्सुखास्वाद रसाद् अमीष्वियान् बभूव कालो ध्रुवन्न शीघ्रताम् तपोभिरेषा मतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारद प्रदर्शितात्मा भवतात्मतां ययौ कृपाबलेनैव पुरः प्रचेतसां प्रकाशमागाः पतगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चित भुजाभिरष्टाभिरुदञ्चितद्युतिः प्र प्रचेतसान्तावदया च तामपि त्वमेव कारुण्यभराद्वराणदाः भवद्विचिन्तापि शिवाय देहिनां भवद्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तान्तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽस्तु दक्षो ननु तत्क्षणाक्षमां प्रयास्यथेति न्यगद्धो मुदैवतान् ततक्षते भूतलरोधिनस्त्वरून् ततक्षते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैक्षदत्तान्तनयामवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं च सुतं कृताध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविधः त्वमीश वातालयनाथ पाहि माम् इति श्रीमन्नारायणीये प्राचेत प्राचेतसकथानुवर्णनं नाम एकोनविंशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते